श्रीगुरुचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमो नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीहरये परमात्मने प्रणतः क्लेशमिटाओ प्रभो गोविन्दाय नमो नमः। ॐ यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूव्रते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शिषेण पावनानि च सर्वसा युधिष्ठिराशान्तनवं पुनरेवाभ्यभाषिता। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवन्तः कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तो जन्मसंसारबन्धनात्। भीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं। स्तो नाम सहस्रेण पुरुषा शततोऽतिता। त्वमेवाचार्चया नित्यं भक्त्या पुरुषमव्ययम्। ध्यानस्तु मनमस्यं च यजमानस्वमेव च। अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरा। लोकध्यक्षस्तो नित्यं सर्वदुःखातिगो भवेत्। ब्राह्मणं सर्वधर्माज्ञं लोकानां कीर्तिवर्धनं। लोकनाथं महद्भूतं सर्वभूतो भवद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मता। किं जपन्मुच्यते जन्तु एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तुवैरर्चे नरः सदा। परमं यो महातेजा परमं यो महातपा। परमं यो महद्ब्रह्म परमं यो परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं। दैवतं देवतानां च भूतानां यो व्यापिता। यतः सर्वाणि भूतानि भवन्त्यानि युगागमे। यस्मिन् प्रलयं यन्ति पुनरेव युगक्षये।